हरि ओम ऋतं वाजं प्रपद्ये मनोजजोः प्रपद्ये सामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागो जहस्तहोजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो पातृणं बृहस्पतिर्मेतद्दधातु षण्णो भवतु भुवनस्य जस्पतिः ॐ ॐ ॐ कयानश्चित्र आभुवदोते सदा हृदः सखा कया सतिष्ठया वृता तस्त्वा सत्यो मदानामघो विष्ठो वत्सदन्धसः क्रीडा चिदारुजेवसु अभेघुणः सखेनामभिता चरित्रीणाम् शतं भवाश्योतिभिः तया त्वन्न गोत्याभिप्रमन्दसे बृखन्न तया स्तोतृभ्य आभर इन्द्रो विश्वस्य राजते शन्नो अस्तु द्विपदे शं चतुपदे शन्नो मित्रः शं वरुणः शन्नो भवद्वर्जम शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवत दुषन्नस्तपतु सूर्यः शन्नः कनिकृतदेवः पर्जन्यो अभिवरिखतु अहानि सम्भवन्तो नः शघो रात्रेः प्रतिधीयताम् शन्न इन्द्राग्ने भवतामवोभिः शन्न इन्द्रा वरुणा रातहव्या शन्न इन्द्रा पोखनं वाजसा तोषमिन्द्रा सोमा सुविताय शञ्जोः शन्नो देवीरभिष्टय आपो भवन्तु पेदये शञ्जोरभिस्रवन्तो नः स्यो न पृथिविनो भवान् वृक्षरा निवेशनि जच्छानः शर्म सप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उषतेरेव मातरः तस्मारङ्गमामवो जस्यक्षयाय जिन्वथ आपो जनयथा जनः द्यौः शान्तिरन्तरिक्षु शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वघो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृतेर्धृघो मित्रस्य मा चक्षुखा सर्वाणि भूतानि समेक्षन्ताम् मित्रस्याहं चक्षुखा सर्वाणि भूतानि समेक्ष्य मित्रस्य चक्षुखा समेक्षामहे धृते धृगोहमाज्योक्ते सन्दृशि जिव्या संयोक्ते सन्दृशि जिव्या सम् नमस्ते हरसे शोचिके नमस्ते अस्पर्शिके अन्यास्ते अस्मत्तपन्तो हेतयः पावको अस्मभ्यक्तो शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनयज्ञवे नमस्ते भगवन्नस्तु यतः स्वः समीहसे यतो जतः समीहसे ततो नो अभयं कुरु
शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियाण आपोखदयः सन्तु दुर्मित्र्यास्पस्मै सन्तु जोष्मान् भ्रेष्टिजन् च वयन् विग्मः तच्चक्षुर्देवहितम् पुरस्ताच्छुक्रमुच्चारत पश्येम शरदः शतम् जीवेम शरदः शतघो शृणुयाम शरदः शतम् बभ्रवाम शरदः शतमदीनाः श्याम शरदः शतम् भूयश्च शरदः शतात् श